స్టార్ట్. అందరికీ నమస్కారం. నా పేరు హరిప్రాల యోగానంద శాస్త్రి. మా అమ్మగారి పేరు హరిప్రాల శ్రీవీణ. మా నాన్నగారి పేరు హరిప్రాల కళ్యాణ్ శాస్త్రి. మా భగవద్గీత టీచర్ పేరు సుధీరామం. ఇప్పుడు నేను అర్జున విషాద యోగాన్ని చెప్పబోతున్నాను. ఓం శ్రీ కృష్ణాయ పరమాత్మనే నమః. శ్రీమద్భగవద్గీత అత ప్రథమోऽధ్యాయः. అర్జున విషాద యోగः. ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవः మామకాః పాండవాశ్చైవ కిమకుర్వత సంజయ. సంజయ ఉవాచ దృష్ట్వా తు పాండవానీకం వ్యూఢం దుర్యోధనస్తదా ఆచార్యముపసంగమ్య రాజా వచనమబ్రవీత్. పశ్యైతాం పాండుపుత్రాణమాచార్యమాతీంచము వ్యూఢాం ద్రుపదపుత్రేణ తవ శిష్యేన ధీమత. అత్ర శూరా మహేశ్వాసః భీమార్జున సమాయుధి. యుయుధానో విరాటశ్చ ద్రుపదశ్చ మహారథాః. దృష్టకేతుశ్చేకితానః కాశీరాజశ్చ వీర్యవాన్. పురుజిత్ కుంతిభోజశ్చ శైబ్యశ్చ నరపుంగవః. युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान्. सौभद्रो द्रौपदेयाश्च सर्व एव महारथः. अस्माकं तु विशिष्टा ये तान् निबोध द्विजोत्तम. नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते. भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः. अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च. अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः. नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः. अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं. पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम्. अयनेषु च सर्वेषु यदा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि. तस्य संजनयन् हर्षं कुरुवृद्धः पितामहः. सिंहनादं विनद्योच्चैः शङ्खान् प्रतापवान्. ततः शङ्खाश्च भैर्यश्च पणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मुलो भवतु. ततः श्वेतैर्हयैर्युक्ते महती स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदद्मतुः. पांचजन्यं हृषीकेशः देवदत्तं धनञ्जयः. पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मवृकोदरः. अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः. नकुलः सहदेवश्च सुघोषमणिपुष्पकौ. काश्यश्च परमेश्वासः शिखण्डी च महारथः. दृष्टद्युम्नो विराटश्च सात्यकिश्च पराजितः. द्रुपदो द्रौपदेयाश्च सर्वसः पृथिवीपते. सौभद्रश्च महाबाहुः शङ्खान् दद्मुः पृथक् पृथक्. सघोषो धार्तराष्ट्राणां हृदयानि व्यधारयत्. नभश्च पृथिवीं चैव तुमुलो व्यमुनाथयन्. अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः. प्रवृत्ते शस्त्रसम्पादे धनुरुद्यम पाण्डवः. हृषीकेशं तदा वाक्यम् इदमाह महीपते. अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत. यावदेतान् निरीक्षेऽहं योद्धुकामानवस्थितान्. कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमम्. योत्सुमानानवेक्षेऽहं ययेतेऽत्र समागताः. धार्तराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचिकीर्षवः. संजय उवाच एवमुक्तो हृषीकेशः गुडाकेशेन भारत. सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम्. भीष्मद्रोणौ प्रमुखतः सर्वेषां च महीक्षिताम्. उवाच पार्थ पश्चैतान् समवेतान् कुरूनिति. तत्र पश्यस्थितान् पार्थः पितॄणत पितामहान्. आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सुखींस्तदा. स्वसुरान् सुहृदश्चैव सेनयोरुभयोरपि. तान् समीक्ष्य स कौन्तेय सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टः विषिदन्निदमब्रवीत्. अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सं समुपस्थितं. सीदन्ति मम गात्राणि मुखं च परिचक्षति. वेपतुश्च शरीरे मे रोमहर्षश्च जायते. गाण्डीवं स्रंसते हस्तात् वक्ष्येव परिदह्यते. न च शक्नोम्यमस्तातुं भ्रमतीमथ मे मनः. निमित्तानि च पश्यामि विपरीतानि केशव. न च श्रेयोऽनुपश्यामि हत्वा स्वजनमाहवे. न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च. किन्नो राज्येन गोविन्द किं भोगैर्जीवितेन वा. येषामर्थे काङ्क्षितन्नः राज्यं भोगः सुखानि च.
तैमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्याः पितरः पुत्राः तदेव च पितामहाः मातुलाश्वशुराः पौत्राः श्यालाः सम्बन्धिनस्तथा एतान् हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतो किं न महीकृते निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्यार्जनार्दन पापमेवाश्रयेदस्मान् हत्वेतानाततायिनः तस्मान् नार्ह वयं हस्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येति न पश्यन्ति लोभोपहति चेतसः कुलक्षये कृतं दोषं प्रपश्यत् मित्रद्रोहे च पातकं कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुं कुलक्षये कृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मस्सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युतम् अधर्माभिभवात् कृष्ण प्रत्युषन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेया जायते वर्णसंकरः संकरो नरकायैव कुलग्नानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः दोषैरेतैः कुलग्नानां वर्णसंकरकारकैः उत्साज्यं चेजातिधर्मः कुलधर्मस्य शाश्वताः उत्सन्न कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासः भवतीत्यनुशुश्रमाम् अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तु स्वजनमद्युता यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् संजय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य स्वशरं चापं शोकसंविघ्नमानतः ओं तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः. ఓకే నందు, కొన్ని చిన్న చిన్నవి మిస్టేక్స్, దీర్ఘాలు విసర్గాలు కొంచెం మిస్టేక్స్ వచ్చాయి. అంటే ఇక్కడ మహేష్ వాసహ మహారథ అన్నదే మహారథ అన్నావు. ఇక్కడ మహారథ ఉంటే మహారథ అన్నది రివర్స్ లో చెప్పావు. భీమ కర్మ వృకోదర కర్మ అక్కడ కూడా దీర్ఘం పోయింది. కుంతిపుత్రో అని అన్నావు. అట్లా కొన్ని అవి చూసుకోవాలమ్మా. ఇక్కడ కూడా కౌంతేయ విసర్గ పోయింది. అక్కడ చిన్న చిన్న మిస్టేక్స్ ని ఒకసారి కవర్ చేసేసుకో. ఓకేనా? ఓకే. థ్యాంక్ యూ.